शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे पञ्चमोऽध्यायः। श्रीशुक उवाच द्वारिद्युनद्या ऋषभः कुरूणां मैत्रेयम् आसीनम् अगाधबोधम् क्षत्ता उपसृत्य अच्युतभावशुद्धः पप्रच्छ सौशील्य गुणा अभितृप्तः। विदुर उवाच सुखाय कर्माणि करोति लोकः न तैः सुखं वा अन्यद् उपारमं वा विन्देत भूयः तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः। जनस्य कृष्णाद् विमुखस्य दैवाद् अधर्मशीलस्य सुदुःखितस्य अनुग्रहाय इह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य। तत् साधुवर्य आदिश वर्त्म शं नः सम्राधितो भगवान् येन पुंसां हृदि स्थितः यच्छति भक्तिपूते ज्ञानं सतत्व अधिगमं पुराणं करोति कर्माणि कृत अवतारः यानि आत्मतन्त्रः भगवान् त्र्यधीशः यथा ससर्ज अग्र इदं निरीहः संस्थाप्य वृत्तिं जगतः विधत्ते यथा पुनः स्वे ख इदं निवेश्य शेते गुहायां स निवृत्तवृत्तिः योगेश्वर अधीश्वर एक एतद् अनुप्रविष्टः बहुधा यथा आसीत् क्रीडन् विधत्ते द्विज गोसुराणां क्षेमाय कर्माणि अवतारभेदैः मनो न तृप्यति अपि शृण्वतां नः सुश्लोकमौळेः चरित अमृतानि यैः तत्त्वभेदैः अधिलोकनाथः लोकान् अलोकान् सह लोकपालान् अचीक्लृपद् यत्र हि सर्वसत्त्वनिकायभेदः अधिकृतः प्रतीतः येन प्रजानाम् उत आत्मकर्म रूप अभिधानां च भिदां व्यधत्त नारायणः विश्वसृग् आत्मयोनिः एतच्च नः वर्णय विप्रवर्य परावरेषां भगवन् व्रतानि
श्रुतानि मे व्यासमुखाद् अभीक्ष्णम् अतृप्नुमक्षुल्ल सुख आवहानां तेषामृते कृष्णकथ अमृत औघात् कः तृप्नुयात् तीर्थपदः अभिधानात् सत्रेषु वः सूरिभिः ईड्यमानात् यः कर्णनाडीं पुरुषस्य यातः भवप्रदां गेहरतिं छिनत्तीं मुनिः विवक्षुः भगवद् गुणानां सखापिते भारतमाह कृष्णः यस्मिन् नृणां ग्राम्यसुख अनुवादैः मतिः गृहीता नु हरेः कथायां सा श्रद्दधानस्य विवर्धमानां विरक्तिम् अन्यत्र करोति पुंसः हरेः पद अनुस्मृति निर्वृतस्य समस्त दुःख अप्ययमाशु धत्ते तान् शोच्य शोच्यान् अविदः अनुशोचे हरेः कथायां विमुखान् अघेन क्षिणोति देवः अनिमिषस्तु येषाम् आयुर्वृथा वादगति स्मृतीनां तदस्य कौशारव शर्मदातुः हरेः कथाम् एव कथासु सारम् उद्धृत्य पुष्पेभ्य इव आर्तबन्धः शिवाय नः कीर्तय तीर्थकीर्तेः स विश्वजन्मस्थितिसंयम अर्थे कृत अवतारः प्रगृहीतशक्तिः चकार कर्माणि अतिपूरुषाणि यानीश्वरः कीर्तय तानि मह्यं श्रीशुक उवाच स एवं भगवान् पृष्टः क्षत्रा कौशारविः मुनिः पुंसां निःश्रेयस अर्थेन तमाह बहु मानयन् मैत्रेयो उवाच साधु पृष्ठं त्वया साधो लोकान् साधु अनुगृह्णता कीर्तिं वितन्वता लोके आत्मनः अधोक्षज आत्मनः नैतद् चित्रं त्वयि क्षत्तः बादरायण वीर्यजे गृहीतः अनन्यभावेन यत्त्वया हरिः ईश्वरः माण्डव्य शापाद् भगवान् प्रजा संयमनो यमः भ्रातुः क्षेत्रे भुजिष्यायां जातः सत्यवती सुतात् भवान् भगवतो नित्यं सम्मतः सानुगस्य च यस्य ज्ञान उपदेशाय मा आदिशद् भगवान् व्रजन् अथ ते भगवन् लीला योगमाया उपबृंहिताः विश्वस्थिति उद्भव अन्त अर्था वर्णयामि अनुपूर्वशः भगवान् एक आसेदम् अग्र आत्मा आत्मनां विभुः आत्म इच्छा अनुगतौ आत्मा नानामति उपलक्षणः स वा एष तदा द्रष्टा न अपश्यद् दृश्यम् एकराट् मेने असन्तम् इव आत्मानं सुप्तशक्तिः असुप्तदृक् सा वा एतस्य संद्रष्टुः शक्तिः सद् असद् आत्मिका माया नाम महाभाग ययेदं निर्ममे विभुः कालवृत्त्या तु मायायां गुणमय्याम् अधोक्षजः पुरुषेण आत्मभूतेन वीर्यम् आधत्त वीर्यवान्
ततः अभवन् महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञान आत्मा आत्मदेहस्थं विश्वं व्यञ्जन् तमोनुदः सः अपि अंशगुणकाल आत्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोद् आत्मा विश्वस्य अस्य सिसृक्षया महत् तत्त्वाद् विकुर्वाणाद् अहं तत्त्वं व्यजायत कार्यकारणकर्तृ आत्मा भूत इन्द्रिय मनोमयः वैकारिकः तैजसः च तामसः च इति अहं त्रिधा अहं तत्त्वाद् विकुर्वाणाद् मनः वैकारिकाद् अभूत् वैकारिकाः च ये देवा अर्थ अभिव्यञ्जनं यतः तैजसान् इन्द्रियाणि एव ज्ञानकर्ममयानि च तामसः भूतसूक्ष्मादिः यतः खं लिङ्गम् आत्मनः कालमाया अंशयोगेन भगवद्वीक्षितं नभः नभसः अनुसृतं स्पर्शं विकुर्वन् निर्ममे अनिलम् अनिलः अपि विकुर्वाणः नभसः उरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिः लोकस्य लोचनम् अनिलेन अन्वितं ज्योतिः विकुर्वत् परवीक्षितम् आधत्त अम्भः रसमयं कालमाया अंशयोगतः ज्योतिषा अम्भः अनुसंसृष्टं विकुर्वत् ब्रह्मवीक्षितं महीं गन्धगुणाम् आधात् कालमाया अंशयोगतः भूतानां नभ आदीनां यद्यद् भव्य अवरवरं तेषां पर अनुसंसर्गाद् यथा संख्यं गुणान् विदुः एते देवाः कला विष्णोः कालमाया अंशलिङ्गिनः नानात्वात् स्वक्रियान् ईशाः प्रोचुः प्राञ्जलयः विभुं देवा ऊचुः नमाम ते देव पद अरविन्दं प्रपन्नताप उपशम आतपत्रं यन्मूलकेता यतयो अञ्जसा उरु संसारदुःखं बहिः उत्क्षिपन्ति धातः यद् अस्मिन् भव ईश जीवाः तापत्रयेण उपहता न शर्म आत्मन् लभन्ते भगवन् तव अङ्घ्रिः छायां सविद्याम् अत आश्रयेम मार्गन्ति यत्ते मुखपद्मनीडैः छन्दः सुपर्णैः ऋषयः विविक्ते यस्य अघमर्ष उदसरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः यत् श्रद्धया श्रुतवत्या च भक्त्या संमृज्यमाने हृदये अवधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम तत्ते अङ्घ्रि सरोजपीठं विश्वस्य जन्मस्थिति संयम अर्थे कृत अवतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छति अभयं स्वपुंसां यत् स अनुबन्धे असति
देहगेहे मम अहम् इति ऊढदुराग्रहाणां पुंसां सुदूरं वसतः अपि पुर्यां भजेम तत्ते भगवन् पदाब्जं तान् वै हि असद्वृत्तिभिः अक्षिभिः ये पर आहृता अन्तर्मनसः परेश अथो न पश्यन्ति उरुगाय नूनं ये ते पदन्यासविलासलक्ष्म्याः पानेन ते देव कथासुधायाः प्रवृद्धभक्त्या विशद आशया ये वैराग्यसारं प्रतिलभ्य बोधं यथा अञ्जसा अन्वीयुः अकुण्ठधिष्ण्यं तथा अपरे च आत्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठां त्वाम् एव धीराः पुरुषं विशन्ति तेषां श्रमः स्याद् न तु सेवया ते तत्ते वयं लोकसिसृक्षयाद्य त्वया अनुसृष्ट अस्त्रिभिः आत्मभिः स्म सर्वे वियुक्ताः स्वविहारतन्त्रं न शक्नुमः तत् प्रतिहर्तवे ते यावद् बलिं तेज हराम काले यथा वयं च अन्नमदाम यत्र यथाः अभयेषां त इमे हि लोका बलिं हरन्तः अन्नम् अदन्ति अनूहाः त्वं नः सुराणाम् असि स अन्वयानां कूटस्थ आद्यः पुरुषः पुराणः त्वं देव शक्त्यां गुणकर्मयोनौ रेतः तु अजायां कविम् आदधे अजः ततः वयं सत्प्रमुखा यद् अर्थे बभूविम आत्मन् करवाम किं ते त्वं नः स्वचक्षुः परिदेहि शक्त्या देवक्रिया अर्थे यद् अनुग्रहाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे पञ्चमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे पञ्चमोऽध्यायः। श्रीशुक उवाच द्वारिद्युनद्या ऋषभः कुरूणां मैत्रेयमासीनमगाधबोधं क्षत्तोपसृत्याच्युतभावशुद्धः पप्रच्छ सौशील्यगुणाभितृप्तः। विदुर उवाच सुखाय कर्माणि करोति लोको न तैः सुखं वान्यदुपारमं वा विन्देद भूयस्तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः। जनस्य कृष्णाद्विमुखस्य दैवाद् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य। तत्साधुवर्यादिश वर्त्म शम्नः संराधितो भगवान् येन पुंसां हृदि स्थितो यच्छति भक्तिपूते ज्ञानं सतत्त्वादिगमं पुराणं करोति कर्माणि कृतावतारो
यान्यात्मतन्त्रो भगवांस्त्र्यधीशः यथा ससर्जाग्र इदं निरीहः संस्थाप्य वृत्तिं जगतो विधत्ते यथा पुनस्वेख इदं निवेश्य शेते गुहायां स निवृत्तवृत्तिः योगेश्वराधीश्वर एक एतद् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विधत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेश्चरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथो लोकानलोकान् सह लोकपालान् अचीक्लृपद्यत्र हि सर्वसत्त्वनिकायभेदोऽधिकृतः प्रतीतः येन प्रजानामुत आत्मकर्मरूपाभिधानां च भिदां व्यधत्त नारायणो विश्वसृडात्मयोनिः एतच्च नो वर्णय विप्रवर्य परावरेषां भगवन्व्रतानि श्रुतानि मे व्यासमुखादभीक्ष्णम् अतृप्नुमक्षुल्लसुखावहानां तेषामृते कृष्णकथामृतौघात् कस्तृप्नुयात्तीर्थपदोभिधानात् सत्रेषु वः सूरिभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातो भवप्रदां गेहरतिं छिनत्ति मुनिर्विवक्षुर्भगवद्गुणानां सखापिते भारतमाह कृष्णः यस्मिन् नृणां ग्राम्यसुखानुवादैः मतिर्गृहीतानुहरेः कथायां सा श्रद्दधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरेः पदानुस्मृतिनिर्वृतस्य समस्तदुःखाप्ययमाशु धत्ते ताञ्चोच्य शोच्यानविदोऽनुशोचे हरे कथायां विमुखानघेन क्षिणोति देवो निमिषस्तु येषाम् आयुर्वृथा वादगतिस्मृतीनां तदस्य कौशारवशर्मदातुः हरे कथामेव कथासु सारम् उद्धृत्य पुष्पेभ्य इवार्तबन्धो शिवाय न कीर्तयतीर्थकीर्तेः स विश्वजन्मस्थितिसंयमार्थे कृतावतारः प्रगृहीतशक्तिः चकार कर्माण्यतिपूरुषाणि यानीश्वरः कीर्तय तानि मह्यम् श्रीशुक उवाच स एवं भगवान् पृष्टः क्षत्राकौशारविर्मुनिः पुंसां निःश्रेयसार्थेन तमाह बहुमानयन् मैत्रेय उवाच साधु पृष्टं त्वया साधो लोकान् साध्वनुगृह्णता कीर्तिं वितन्वता लोके आत्मनो धोक्षजात्मनः नैतच्चित्रं त्वयि क्षत्तः बादरायणवीर्यजे गृहीतोऽनन्यभावेन यत्त्वया हरिरीश्वरः माण्डव्यशापाद्भगवान् प्रजासंयमनो यमः भ्रातुः क्षेत्रे भुजिष्यायां जातः सत्यवती सुतात् भवान् भगवतो नित्यं सम्मतः सानुगस्य च यस्य ज्ञानोपदेशाय मादिशद्भगवान् व्रजन् अथ ते भगवल्लीला योगमायोपबृंहिताः विश्वस्थित्युद्भवान्तार्थ वर्णयाम्यनुपूर्वशः भगवानेक आसेदमग्र आत्मा आत्मनां विभुः आत्मेच्छानुगतावात्मा नानामत्युपलक्षणः
स वा एष तदा द्रष्टा नापश्यदृश्यमेकराट् मेने सन्तमिवात्मानं सुप्तशक्तिरसुप्तदृक् सा वा एतस्य संद्रष्टुः शक्तिः सदसदात्मिका माया नाम महाभाग ययेदं निर्ममे विभुः कालवृत्त्या तु मायायां गुणमय्यामधोक्षजः पुरुषेणात्मभूतेन वीर्यमाधत्त वीर्यवान् ततो भवन्महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञानात्मा आत्मदेहस्थं विश्वं यञ्जन्स्तमोनुदः सोऽप्यंशगुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा विश्वस्यास्य सिसृक्षया महत्तत्त्वाद्विकुर्वाणादहं तत्त्वं यजायत कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोमयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा अहं तत्त्वाद्विकुर्वाणान् मनो वैकारिकादभूत् वैकारिकाश्च ये देवा अर्थाभिव्यञ्जनं यतः तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादिर्यथखं लिङ्गमात्मनः कालमायांशयोगेन भगवद्वीक्षितं नभः नभसोऽनुसृतं स्पर्शं विकुर्वन्निर्ममेनिलम् अनिलोऽपि विकुर्वाणो नभसोरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिर्विकुर्वत्परवीक्षितम् आधत्ताम्भोरसमयं कालमायांशयोगतः ज्योतिषाम्भोनुसंसृष्टं विकुर्वद्ब्रह्मवीक्षितं महीं गन्धगुणमाधात् कालमायांशयोगतः भूतानां नभ आदीनां यद्यद्भव्यावरावरं तेषां परानुसंसर्गाद्यथासङ्ख्यं गुणान् विदुः एते देवा कलाविष्णोः कालमायांशलिङ्गिनः नानात्वात् स्वक्रियानीशाः प्रोचुः प्राञ्जलयो विभुं देवा ऊचुः नमामते देवपदारविन्दं प्रपन्नतापोपशमातपत्रं यन्मूलकेतायतयोञ्जसोरु संसारदुःखं बहिरुत्क्षिपन्ति धातर्यदस्मिन् भव ईश जीवास्तापत्रयेणोपहता न शर्म आत्मन्लभन्ते भगवंस्तवाङ्घ्रिच्छायां सविद्यामत आश्रयेम मार्गन्ति यत्ते मुखपद्मनीढैः छन्दःसुपर्णैर्ऋषयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः यच्छ्रद्धया श्रुतवत्या च भक्त्या संमृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम तत्तेऽङ्घ्रिसरोजपीठं विश्वस्य जन्मस्थितिसंयमार्थे कृतावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसां यत्सानुबन्धे सति देहगेहे ममाहमित्यूढदुराग्रहाणां
पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन्पदाब्जं तान् वैह्यसद्वृत्तिभिरक्षिभिर्ये पराहृतान्तर्मनसः परेश अथो न पश्यन्त्युरुगाय नूनं एते पदन्यासविलासलक्ष्म्याः पानेन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशया ये वैराग्यसारं प्रतिलभ्य बोधं यथाञ्जसान्वीयुरकुण्ठधिष्ण्यं तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठां त्वामेव धीराः पुरुषं विशन्ति तेषां श्रमस्यान्न तु सेवया ते तत्ते वयं लोकसृक्षयाद्य त्वयानुसृष्टास्त्रिभिरात्मभिः स्म सर्वे वियुक्ता स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिहर्तवेते यावद्बलिं तेजहरामकाले यथा वयं चान्नमदाम यत्र यथोभयेषां त इमे हि लोका बलिं हरन्तोन्नमदन्त्यनूहाः त्वं नः सुराणामसि सान्वयानां कूटस्थ आद्यः पुरुषः पुराणः त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते त्वं न स्वचक्षुः परिदेहि शक्त्या देवक्रियार्थे यदनुग्रहाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे पञ्चमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।